अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गंगा भाति जटासु यस्य सततं चन्द्रस्तथा मस्तके नागश्चापि गले मनोरमतया कंठे विषं राजते नन्दी यस्य च वाहनं शुभकरं शूलं दुरात्मान्तकृद् यद्भक्तिः सुखधामदा सुविमला काशीपतिं तन्नुमः काशीपतिं तन्नुमः। अखिल भारतीय संस्कृत परिषदा आयोज्यमानायाम् एतस्याम् आचार्यद्वय स्मृति व्याख्यानमालायाम् एतस्याः साधस्पत्यं निभालयन्तः अस्मत् प्रेष्ठाः वरिष्ठाः अधिकारिणः उत्तरप्रदेश सर्वकारस्य श्रीमन्तः डॉक्टर चंद्रभूषण त्रिपाठी महाभागाः बहु कालपर्यन्तं परिषदः एतस्याः सादस्यं निभालयन्तः अथ च इदानीं सेवानिवृत्ताः तथापि परिषदोस्याः मार्गदर्शने सततं संलग्नाः वरिष्ठाः प्रशासनिकाधिकारिणः आचार्याः रमेश चंद्र त्रिपाठी वर्याः लखनऊ विश्वविद्यालयस्य प्राचीन भारतीय इतिहास विषयस्य अध्यक्षाः संकायाध्यक्षाः अथ च तत्र बहूनि पदानि सन्धार्य निवृत्ताः आचार्याः किरण कुमार थपलियाल महाभागाः अस्याः संगोष्ठ्याः व्याख्यानमालायाः विशिष्टातिथयः तत्र भवन्तः श्रीमन्तः आचार्याः उपेन्द्र कुमार द्विवेद महाभागाः परिषदः मंत्रिणः मम प्रेष्ठाः अनुजाः आचार्याः प्रयाग नारायण मिश्र महाभागाः विश्वविद्यालयस्य प्राक्तनाध्यक्षाः संस्कृत विभागस्य गुरुकल्पाः आचार्याः रमाशंकर मिश्र महाभागाः अस्माकं ज्येष्ठवराणाम् आचार्य ब्रजेश कुमार शुक्ल महाभागानां धर्मपत्नी समागता अस्माकं भ्रातृजाया पूज्यवर्या एवमेव भगिनीवर्या ऋचा अथ च अस्माकं वधूः अपि अत्र समागता एवमेव संस्कृत विभागस्य अध्यक्षाः आचार्याः अभिमन्यु सिंह महाभागाः तत्र गौरव सिंह महाभागः एवमेव सत्यकेतु महाभागः अथ च समितौ अस्यां समुपस्थिताः मातृशक्तयः भ्रातरश्च अद्य पुण्यस्मरणे वयं समुपस्थिताः स्मः। वस्तुतः एतत् आचार्यद्वयी स्वकीयकर्मणः स्वकीयवैदुष्येण च समग्रमपि सारस्वतं जगत् आलोकयन्ती आसीत्। तत्र आचार्याः कालिया महाभागाः प्रायशः गुरुकल्पाः आसन् अथ च दर्शनस्य न केवलं दर्शनस्य तत्र विशिष्टाद्वैत वेदान्तस्य ते अत्यन्तं श्लक्षणाः विपश्चित आसन्। एवमेव आचार्याः ब्रजेश कुमार शुक्ल महाभागाः ते अस्मत्तः वर्षैक ज्येष्ठाः एक साल पर्यन्तं, किन्तु अस्माकम्
आवयोर्मध्ये अत्यन्तं स्नेह आसीत्, अत्यन्तं समादर आसीत् इति कृत्वा उभयमपि स्मारं स्मारं एकतो न चेतः मुमुद्यते अपरतश्च दूयते। सममेव भावद्वयम् अस्माकं हृत्सु समागत्य चकास। अद्य तनीयः विषयः यः खलु अस्माकं पुरतः स्थापितः सोऽस्ति आधुनिक विज्ञानस्य वैदिक विज्ञानस्य विशेषतः भौतिक विज्ञानस्य कः सम्बन्धो वर्तते। भौतिक विज्ञानस्य आधुनिक भौतिक विज्ञानस्य कानि खलु बीजानि तत्र अस्माकं वेदेषु सामान्यतः विशेषतश्च ऋग्वेदे द्रष्टुं पार्यन्ते। मया समग्रोऽपि वेदोदधिः न लब्धः, तथापि तत्र ऋग्वेदं समाश्रित्य ये भावाः, ये विचाराः, ये प्रकाशाः तत्र राजन्ते तमाम, तान् विचारान् समाश्रित्य तान् विचारान् उरीकृत्य तत्र आधुनिक विज्ञाने का तदीया दृष्टिः इति विचारस्य विषयः अस्माकं पुरतः समायाति। तत्र आदौ नैके पक्षाः सन्ति, यान् पक्षान् समाश्रित्य विचारं कर्तुं शक्यते। तत्र सर्वप्रथमं भाषाजन्यः विचारः समायाति। अस्माकं वैदिकर्षीणां भाषा कीदृशी अस्ति, आधुनिक वैज्ञानिकानां तथाकथित भौतिक वैज्ञानिकानां च भाषा कीदृशी अस्ति इत्यत्र यदि विचारः सम्यक्तया क्रियते चेत् वयं ज्ञातुं प्रभवामः यत् सर्वप्रथमं वेदस्य ऋग्वेदस्य या भाषा अस्ति सा भाषा कूटरचिता अस्ति। तत्र रेडिल्स्, तत्र एतादृशाः शब्दाः सन्ति, यान् शब्दान् श्रुत्वा साक्षात् कस्यचन अर्थस्य प्रवृत्तिर्भवति, किन्तु आपाततः अन्तःस्थले गमने सति ज्ञायते यत् एतानि तु कानिचन प्रतीकानि सन्ति। ऋषयः प्रतीकमाध्यमेन स्वकीयं हार्दं ब्रुवते। तादृशी भाषा यदि अस्माकीना न भवति तर्हि का गतिः स्यात् वेद समुद्रे अवगाहनस्य। अतः एतादृशी स्थितिरेव तत्र आधुनिक भौतिक विज्ञानस्यापि अस्ति। तत्र महान्तः विद्वांसः, ये महान्तो वैज्ञानिकाः सन्ति, ते कथयन्ति यत् विज्ञानस्य भाषा सामान्या भाषा न भवति। यदि परमाणवः ये सन्ति, परमाणूनां चरित्रं, परमाणूनां स्वरूपं, परमाणूनां अवगतिः सामान्य भाषया कर्तुं न शक्यते। तत्र विशिष्टया कयाचन भाषया भवितव्यमेव भवति। अतः उभयत्र भाषाजन्यं काठिन्यम् अस्माकं दृष्टिपथं समायात्येव। ततश्च यदि सृष्टि विषये विचारयामश्चेत् बहवः राद्धान्ताः आधुनिक वैज्ञानिकैः समुपस्थापिताः। ऋग्वेदीय ऋषयोऽपि विविधान् राद्धान्तां प्रतिष्ठयामासु। तत्र पाश्चात्य दृष्ट्या विचारे कृते सति अवगम्यते यत् सर्वप्रथमं ते सृष्टि विषये बिग बैंग थियरी इत्याख्यं कंचन सिद्धांतं, कंचन पक्षं स्थापयामासु। किमस्ति बिग बैंग थियरी? कोऽस्ति राद्धान्तः? कीदृशः अयं सिद्धान्तः?
इति जिज्ञासायां प्रायः स्टीफेन हॉकिंग इत्याख्यः कश्चन विद्वान् येन अ ब्रीफ हिस्ट्री ऑफ टाइम इत्याख्यः किंचन ग्रंथरत्नं प्रणयन। तत् भारतीय परंपरायां, भारतीय ज्ञान परंपरायां विविधानि रत्नानि वैज्ञानिक तत्त्वानि तत्र तत्र तकनीकी तत्त्वानि, तत्र अभियांत्रिकी तत्त्वानि, तत्र विविधानि विज्ञानानि विराजन्त एव। तेषां ज्ञानं कथं भूयात् इति धिया अहं मूलतः कलायाः छात्रः, कलायाः विद्यार्थित्वेन आसम्। तदा मया भौतिक विज्ञानम् अध्येयमिति धिया तत्र केनचित् मित्रेण ग्रन्थद्वयम् उपायनीकृतम्। प्रथमो ग्रन्थ आसीत् द टाउ ऑफ फिजिक्स। तस्य लेखकः वर्तते J.F. फ्रिट्ज कापरा महोदयः। तेन ग्रन्थेन भौतिक विज्ञानस्य कानिचन तत्त्वानि मया अधिगतानि। तत्र तानि तत्त्वानि अन्वेष्टुम् अहं प्राभवम्, वेदं समुपगतवान्। एवमेव ए ब्रीफ हिस्ट्री ऑफ टाइम इत्याख्यः अपरोपि ग्रन्थः मया अधीतः। तदृशापि केचन सिद्धान्ताः, केचन पक्षाः तत्रत्याः समुद्घाटिताः। तान् पक्षानपि अहं वेदेषु अन्विष्टवान् इत्याधारेणैव किञ्चित् वक्तुमुत्सहे। तत्र बिग बैंग थियरी इत्यत्र किमस्ति? तेषां मतानुसारेण तेषां वाक्यानि मया लिखितानि वर्तते। आवश्यकता नास्ति उद्धरणस्य, केवलं सारांशरूपेण मया एतानि प्रस्तूयन्ते। यतोहि 7 होरावधि 2 होरावधि वा कालः भवति, तर्हि तेषां वाक्यान्यादाय, ऋषीणां वाक्यान्यादाय, मन्त्रान् आदाय वक्तुं शक्यते। किन्तु परिचयरूपेण केचन पक्षाः मया अत्र समुपस्थाप्यन्ते। अतः बिग बैंग थियरी इत्यत्र तत्र सृष्ट्यादौ, सृष्ट्यारम्भे कश्चन तापः, अत्यन्तं तापः आसीत्। सृष्टिर्नासीत्। तत् कालान्तरेण मन्ये गुणानां, मन्ये रसानां, मन्ये अन्येषां केषाञ्चन तत्त्वानां प्रभावेण सः तपमानः कश्चन पदार्थः विस्फोटं जगाम, स्फुटितवान्। तस्मिन् स्फुटिते सति तत्र यः तापमान आसीत् स तापमानः न्यूनीकृतः, अत्यन्तं शीतलत्वं प्राप। तदनन्तरं समग्रापि सृष्टिः अजायत इति तेषां राद्धान्तः आधुनिक भौतिक वैज्ञानिकानां वर्तते। एवमेव अस्माकं ऋषिः किं चिन्तयति विषयेऽस्मिन्? तत्र एकः मन्त्रः अस्माकं पुरतः समायाति। ऋतं च सत्यं चाभिधात् तपसोऽध्यजायत, ततो रात्रे जायत, समुद्रादर्णवादति संवत्सरो अजायत, अहोरात्राणि विदधत् विश्वस्य मिषतो वसि, सूर्या चन्द्रमसौ धाता यथा पूर्वमकल्पयत्, दिवं च पृथ्वीं च अन्तरिक्षपथो स्वः। मन्त्रत्रयं वर्तते। तत् 90-100तमस्य सूक्तस्य 10ममण्डलस्थस्य। तत्र ऋतं च सत्यं च अभिधात् तपसोऽध्यजायत। किं प्रादुर्भूतं सृष्ट्यारम्भे, सृष्टिकाले प्रथमं ऋतं नाम तत्त्वम्, अपरतश्च सत्यं नाम तत्त्वम्। कुतः अजायत तत्त्वद्वयमिदम्? अभिधात् तपसः। कीदृशात् तपसः? अभिधात् तपसः। अभिध इत्युक्ते किं भवति? अत्यन्तम् ऊष्णम्, अत्यन्तं तप्तं यत् तपः आसीत्, तस्य तपसः प्रभावेणैव ऋतं प्रादुरभूत्, सत्यं प्रादुरभूत्। अयं तापः तत्र बिग बैंग सिद्धांत मध्ये द्रष्टुं शक्यते। अन्यत्रापि तपसस्तन्महिना जायतैकं नास्ति सूक्ते वर्तते। तत् परम तत्त्वं
तपसा महिना तपसा महात्मेन यदि तपः किंचन उच्यते तर्हि तापः अपि तत्रैव भवति। बिना तापः अंतर्दाह बिना तापं बिना अंतर्दाहं तपः तप्तुं नैव शक्यते। तत्र पुराणेषु स्मृत्यादिषु वर्तते जलम आपः आपः आसन् ताः आपः तपस् तपो अतप्यत तेनैव तपसा सृष्टिरियं जाता। अतः इदं तपः अयं तापश्च बिग बैंग मध्ये अस्ति तद अस्माकं ऋषीणां दृष्टौ समाया। तृतीयः पक्षः वर्तते तेषां ते पाश्चात्य विद्वांसः वैज्ञानिकाः ईश्वरमपि मन्वन्ति। इदानीं गॉड पार्टिकल सर्वत्र प्रसिद्धं वर्तते। तेषां मतेन ईश्वरद्वारेणैव इयं सृष्टिः जाता। परसिद्धान्तः कश्चन तेषां वर्तते। अस्माकं ऋग्वेदे अस्माकं वेदेषु सर्वत्र क्वचन धाता सृष्टा अस्ति, क्वचन विश्वकर्मा अस्ति, क्वचन प्रजापतिः अस्ति, क्वचन इन्द्रः अस्ति, क्वचन हिरण्यगर्भः अस्ति। एवमेव बहवः ये देवाः सन्ति तेषां देवानां माध्यमेन इयं सृष्टिरजायत इति अस्माकं ऋग्वेदीयं मतं वरिवर्तते। अस्मिन्नेव क्रमे तत्र आधुनिक विज्ञानदृशा ऊर्जायाः महन् महत्त्वं वर्तते। एनर्जी ऊर्जायाः महन् ऊर्जायाः महती भूमिका सृष्टौ वर्तते। भारतीय ऋषिमतेपि ऊर्जायाः तादृशी एव प्रतिष्ठा विभाति तमाम्। कुतश्चेदिति प्रश्ने इति जिज्ञासायां बहवः प्रकाराः पाश्चात्यविद्भिः प्रकाशिताः। तत्र स्टैटिक एनर्जी, काइनेटिक एनर्जी, डिस्क्रीट एनर्जी, वैद्युत ऊर्जा, रासायनिकी ऊर्जा, विविधा ऊर्जास्तत्र भवन्ति। तासाम् ऊर्जानां तेषाम् ऊष्मणाञ्च सहयोगः भवति, योगदानं भवति सृष्टि निर्माणे। अत्र किमस्ति? अत्रापि तदेव अस्ति। अत्र एकः मन्त्रः स्मर्यते, नासदीयसूक्तस्य मन्त्रः। तत्र ऋषिर्वक्ति किं वक्ति? तपसस्तन्महिना जायतेकम् इति मया उक्तम्। आनीदवातं स्वधया तदेकम्। आनीदवातं तदानीं वातः अपि नासदासी नो सदासी तदानीं नासीत् रुजो नो व्योमा परोजत् किमा परीवः कोकस्य कर्मन् नम्भस् किमासीत् गहनं गभीरम् इत्यत्र। न मृत्युरासीत् अमृतं न तर्हि न रत्रयः आसीत् प्रवेश इति सर्वः तत्रत्यः पदार्थक्रमः सर्वं तत्रत्यं वातावरणं वर्तते। तत्र किं कथयति? किमासीत्? आनीदवातं तद् एकं तत् पदेन परामर्श्यते। एकं तदित्युक्ते कस्यचन पदार्थस्य भावः सूच्यते दर्शनदृशा। एकम् इत्युक्ते यः पदार्थः तदानीम् आसीत् सः पदार्थः अद्वितीयः अद्वैतस्वरूपः आसीत् इति वक्ति। तत् एकं तत् इति न भावपदार्थः। यत्किमपि वयं तत् पदेन व्यवहरामः तर्हि तस्य अस्तित्वम् अस्त्येव ज्ञायते। कतिविधं तत् एकमेव तदेकम्। आनीत् इति क्रियापदम्। आनीत् इत्यत्र अनधातुः परागणे अनधातुः आनीत्। यदि तदा वात एव नासीत् तर्हि श्वासः ग्रहीतुं कथं शक्यते इत्येव धिया वक्ति। आनीत् अवाचि इत्युक्ते इदं स्पष्टं भवति यत् तदानीं सृष्टिप्रक्रिया न जाता। सृष्टिप्रक्रिया कथं जायते? तत्र ऊर्जायाः
स्टैटिक स्वरूपमासीत् स्थितिक स्वरूपमासीत् स्थितिक ऊर्जा स्टैटिक ऊर्जा यदा भवति एनर्जी यदा भवति तया ऊर्जया किंचिदपि कर्तुं न शक्यते सैव स्टैटिक एनर्जी स्थितिक ऊर्जा यदा काइनेटिक ऊर्जायां परिवर्तते गतिक ऊर्जायां परिवर्तते तदा सृष्टि भवति यदि अन इति धातुः वर्तते तत्र प्र इति उपसर्गः यदा युज्यते तत्र धातोः पूर्वं तर्हि प्र अन इति प्राण भवति प्राण इत्युक्ते तदेव स्थितिक ऊर्जा गतिक ऊर्जायां परिवर्तते प्राणतत्त्वेनैव समुद्रात् सृष्टिः अतः एतादृशान् सर्वान् उदाहरणानि तत्र सन्ति काइनेटिक ऊर्जायां सत्यां किं भवति तत्रैव पञ्चमः मन्त्रः समायाति अत्यन्तम् अस्वस्थोऽस्मि आगमनस्य मम अवकाशः नासीत् तैत्तरीय ब्राह्मणं रश्मिः कः केवलं किरणाः न सन्ति तत्र रश्मिपदं प्राणतत्त्वस्य ख्यापनाय काइनेटिक ऊर्जा गतिक ऊर्जायाः स्थापनाय वर्तते इति अस्माकीना परम्परा अतः येषां रश्मिः तिरश्चीनः तिर्यगासीत् अधस्विदासीत् उपरिस्विदासीत् अयं रश्मिः उपरितनः आसीत् आहोस्वित् पश्चतनः आसीत् यदा गवाक्षे वयं पश्यामः कस्मिंश्चिदपि गवाक्षे पश्यामः यदि सूर्यस्य रश्मयः अन्तः प्रविशन्ति तदा तत्र काचन रेखा निर्मीयते काचन रेखा बिन्दवः आयान्ति वयम् इदम् अवधारयितुं न शक्नुमः यत् का रेखा उपरितना अस्ति का रेखा अधस्तनी अस्ति इयमेव स्थितिः सृष्टिः किं नाम्ना अवधातुं शक्यते अस्माभिः वेव्स एते तरंगाः ऊर्जायाः एते सर्वेपि तरंगाः सन्ति यैः तरंगैः सृष्टिः कर्तुं शक्येत एवमेव अपरः कश्चन पक्षः सेंस एंड डिजायर आधुनिक in the modern science we see two objects the first is sense then second is desire चेतना इयं चेतना कुतः आसीत् where was that consciousness at the beginning of this creation where was it it was prevailing over the whole cosmos at the time कथं ज्ञातुं शक्यते तर्हि कामस्तदग्रे समवर्तताधि मनसो रेतः प्रथमं यदासीत् सैव काम एकोऽहं बहुप्रजायेयम् एकोऽहं बहुश्यामि इयमेव इच्छाशक्तिः इयमेव इदमेव चैतन्यं जगत् प्रादुर्भवितुं पारयाञ्चक्रे समर्थो भूत् अतः सा इच्छाशक्तिः एवमेव कार्यकारणभावस्य महान महत्व वर्तते आधुनिक विज्ञान दिशा ते कथयन्ति एवरी फिनोमेना विच हैज ए बिगिनिंग मस्ट हैव ए कॉज किमपि कार्यं केनापि कारणेन विना उद्भवितुं न शक्यते इति पाश्चात्य आधुनिक वैज्ञानिकानां सिद्धान्तः अयं सिद्धान्तः क्वास्ते अस्माकं परम्परायां पश्यामः सतो बन्धुमसति निर्विन्दन् हृदि प्रतिष्या कवयो मनीषा मनीषा इति तृतीयान्तं पदं वर्तते सत्यकेतु मनीषा स्वकीय धिया ते ऋषयः क्रान्तप्रज्ञाः अस्माकं ऋषयः सतः प्रवर्तमानस्य दृश्यमानस्य अस्य जगतः बन्धुं कारणम् असति अव्यक्ते परमात्मनि अपश्यन् अविन्दन् प्राप्नुवन्तः लब्धवन्तः
तत्र कार्यकारणस्य यत् साहचर्यं वर्तते तत् साहचर्यम् अस्माकं वैदिकर्षीणां दृष्ट्यामपि दृष्टौ अपि तथैव वर्तते। विना कारणं किमपि कार्यं कर्तुं नैव शक्यते न युज्यते च। एतादृशी दृष्टिः तत्रैव चकास्ति। एवमेव तत्र mind and matter. The next point is mind and matter. They have delineated many times in the whole Western and modern science. Mind plays a vital role there. Matter plays a vital. Without matter, mind cannot work. Without mind, matter cannot prevail. Matter cannot be spreaded. So, एतादृशी स्थितिः कुत्र अस्ति? तत्र भवन्तः सर्वे विदन्ति पुरुष सूक्ते सृष्टि प्रसंगे बहवः जनाः आधुनिकाः एतन् मन्वते यत् भूत सृष्टिः भूत विकारः मानसी सृष्टि से पृथक् स्तः, किन्तु अग्रे गते आगामि विचारकैः तत्र पार्थक्यं नास्ति। तत्र एकस्यैव तत्त्वस्य इदं पक्षद्वयं वर्तते। महत्भूतस्य तत्त्वस्य एकः पक्षः मानसम्, अपरश्च पक्षः भूततत्त्वं भौतिकम्। तत्र पुरुषसूक्ते एकस्मादेव सर्वभूत नाम्नो यज्ञात् मानसी सृष्टि अपि जाता, भूत सृष्टिः अपि जाता। तस्मात् यज्ञात् सर्वभूतः ऋचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मात् यजुस्तस्मात् जायत। एवमेव अपरः मन्त्रः तस्मात् यज्ञात् सर्वभूतः संभृतं वृषदाच्यं पशूंस्ताश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च। कोऽर्थः? अत्र शब्दः केवलं सहायकोऽस्ति, अर्थस्तु ऋषिभिरेव अनुसन्धेयः। तत्र संभृतं पृषदाज्यं, पृषद् किं भवति? बिन्दुः भवति, आज्यं किं भवति? घृतं भवति, न घनीभूतं, बटर इन लिक्विड फॉर्म, तदेव आज्यं भवति। तत्र तेन आज्यं किम्? आज्यम् उत्पत्ति हेतुः, उत्पत्ति मूलम्। तेनैव आज्येन वायव्यान् आरण्यान् ग्राम्याश्च। वायव्याः पशवः के सन्ति? के सन्ति वायव्याः पशवः? तत्र प्राणिक ऊर्जा। आरण्य इत्युक्ते किं भवति? मानसी सृष्टि। ये च ग्राम्याः के भवन्ति? भूत सृष्टि। अतः मानसी सृष्टिः भूत सृष्टिः उभयमपि तत्र सृष्ट्यारम्भे प्रावर्तत इति सर्वैः ज्ञातुं शक्यते। मन्ये अहं कालस्य महिमानं सम्यक् विभर्ति, यतोहि उज्जयिन्यां प्रायशः 18 पर्यन्तं मया तत्र उषित्वा अध्यापितम्। अतः मम 30 निमेषाः इदानीं सम्पूर्णतां यान्ति इत्युक्त्वा एतावत् फिरेव वचोभिः अत्यन्तं कालस्य मर्यादां महिमानम् अहम् अवदधामि स्वकीये मनसि। अतः एतावत् फिरेव वचोभिः अत्र आचार्यद्वयानां पावनस्मरणे पावनस्मृतौ तेषां पावनपादयोः स्वकीयं श्रद्धा सुमनोञ्जलिं समर्प्य विरमामि इति शम्।